ईपीजी पाठशालायाः कृते स्वागतं व्याहरामः। मम नाम राणी लक्ष्मीनरसिंहशास्त्री इति। अहं तिरुपतिस्थराष्ट्रीयसंस्कृतविद्यापीठे व्याकरणविभागे आचार्यरूपेण कार्यं कुर्वन् अस्मि। अहमिदानीं महाभाष्ये तृतीये आह्निके वृद्धिग्रहणप्रयोजनाधिकरणम् इको गुणवृद्धि इति सूत्रे वृद्धिग्रहणस्य कानि कानि प्रयोजनानि वर्तन्ते, किमर्थं वृद्धिग्रहणं कर्तव्यं भवति इति अंशम् अधिकृत्य अत्र प्रस्तोतुम् इच्छामि। एवमेव इको गुणवृद्धि सूत्रे इकः इति पदस्य उपस्थापनेन कुत्र कुत्र प्रयोजनं भवति इति विषयमपि अधिकृत्य, एवम् एतत् सूत्रं स्वतन्त्रविधिः भवति वा न वा इति अंशम् अधिकृत्य अत्र कांश्चित् अंशान् निरूपयितुम् इच्छामि। तत्र प्रथमतः अस्मिन् सूत्रे वृद्धिग्रहणस्य प्रयोजनं किम् इति विचारः क्रियते। अत्र एते अंशाः विचारिताः भवन्ति। वृद्धिग्रहणं प्रथमतः किमर्थं गुणग्रहणं परित्यज्य वृद्धिग्रहणविषये प्रश्नः क्रियते, एवं वृद्धिग्रहणस्य उत्तरार्थम् आवश्यकता इति वार्तिकविचारः, एवं तच्च मृज्यर्थम् इति वार्तिकविचारः, मृज्यर्थमिति चेत् योगविभागात् सिद्धमिति वार्तिकविचारः, एवम् अन्येषां वैयाकरणानां मतस्य उपस्थापनं, वृद्धिपदस्य सिचुवृद्धिरिति सूत्रे उपस्थितिनिरूपणम्, एवं वृद्धिपदस्य अनुपस्थितौ दोषनिरूपणम्, एवम् उत्तरार्थमेव तर्हि वृद्धिग्रहणमिति पुनः निरूपणम्, एवं वृद्धिं बाधित्वा प्रथमम् अन्तरङ्गकार्यनिरूपणं, न सिच्यन्तरङ्गं भवति इत्युपस्थापनमिति एते अंशाः अत्र क्रमशः मया अत्र उपस्थाप्यन्ते। तत्र विचारः एवं प्रारब्धः वर्तते महाभाष्ये। इको गुणवृद्धि इति सूत्रे वृद्धिग्रहणं किमर्थम् इति प्रश्नः क्रियते पूर्वपक्षिणा। तच्छ्रुत्वा अन्यः तटस्थः एवं पृच्छति पूर्वपक्षिणं, किमर्थं विशेषेण वृद्धिग्रहणे एव प्रश्नः क्रियते भवता, न गुणग्रहणे? यदि किञ्चित् गुणग्रहणस्य प्रयोजनमस्ति, वृद्धिग्रहणस्यापि तद्भवितुमर्हति। अतः गुणग्रहणं परित्यज्य केवलं वृद्धिग्रहणविषये एव प्रश्नकरणं भवतः अनुचितमेव भवति इति। तदा पुनः पूर्वपक्षिणा अयमस्ति विशेषः इत्युच्यते। गुणविधौ प्रायशः सर्वत्रापि स्थानी न निर्दिश्यते। तत्र अवश्यं स्थानिनिर्देशार्थं गुणग्रहणं कर्तव्यं भवति। वृद्धिविधौ पुनः सर्वत्रैव स्थानी निर्दिश्यते। यथा अचोइणिति इति णिति च प्रत्यये परे अजन्तस्याङ्गस्य वृद्धिर्भवति इति अचः इति स्थाननिर्देशः क्रियते। एवम् अत उपधायाः अतो वृद्धिर्भवति इति उपधायाः अतः इति स्थाननिर्देशः क्रियते। एवं तद्धितेष्वचामादेः इति णिति च प्रत्यये परे तद्धितेषु अचाम् आदेरचो वृद्धिः भवति इति प्रायशः सर्वत्र यत्र यत्र वृद्धिर्विधीयते तत्र स्थाननिर्देशः, नाम कस्य स्थाने वृद्धिः प्रवर्तते इत्ययम् अंशः तत्र निर्धार्यते। गुणविधौ तावत् एतादृशकार्यविधानं नास्ति। तत्र प्रायशः गुणः भवति इत्युच्यते चेत् कस्य भवति इत्याशङ्कायां गुणग्रहणेन गुणस्य विधानं भवति इति हेतोः तत्र इकः इको गुणवृद्धिः इति सूत्रस्य उपस्थित्या इकः गुणः भवति इत्यर्थः उच्यते। किन्तु वृद्धिविषये तावत् तथा नास्ति। अत्र सर्वत्रापि स्थाननिर्देशः क्रियते इति हेतोः पुनः सूत्रे इको गुणवृद्धि सूत्रे वृद्धिग्रहणस्य का आवश्यकता इति प्रश्नः जायते इति चेत् तत्र वार्तिकाचार्यः एवं समाधानं वदति। रोल् सिद्धान्तिना वार्तिकम् एवमुच्यते, वृद्धिग्रहणमुत्तरार्थम् इति। अष्टाध्यायी सूत्रपाठक्रमः एवं वर्तते। वृद्धिरादैच् अदेङ्गुणः इको गुणवृद्धि न धातुलोपार्थधातुके किङिति च दीधि वे वीटाम् इत्यादि। तत्र किङिति च इति सूत्रेण गुणवृद्धिनिषेधो विधीयते। गित्किं निमित्ते इग्लक्षणे गुणवृद्धिनस्तः इति सूत्रार्थः। अनेन सूत्रेण मृजुधातोः ऋकारस्य
वृद्धिनिषेधः कर्तव्यः। युको गुणवृद्धि इति सूत्रे वृद्धिशब्दः वर्तते चेत् तस्यास्मिन् किङिति च इति सूत्रे अनुवृत्तिः कर्तुं शक्यते। तेन मृष्टः मृष्टवान् इत्यत्र वृद्धिनिषेधः सिद्ध्यति। एवञ्च उत्तरसूत्रे किङिति च इत्यत्र अनुवृत्त्यर्थं वृद्धिग्रहणम् आवश्यकम् इति। तदा पूर्वपक्षिणा पुनः आशंका क्रियते, तत्र मृजेर्वृद्धि इति सूत्रेण वृद्धिर्विधीयते इत्युक्तम्। इतिन् इति च प्रत्यये परे एव सर्वत्रापि वृद्धिर्विधीयते, न किति अथवा ङिति प्रत्यये। तर्हि कितिङ् इति च प्रत्यये परे किङिति च इति सूत्रेण वृद्धिनिषेधं विधातुं वृद्धिग्रहणस्य आवश्यकता एव नास्ति खलु इति चेत् सिद्धान्तिना उच्यते तच्च मृज्यर्थम् इति। मृजेर्वृद्धिः इति सूत्रेण मृजुधातोः विधीयमाना वृद्धिः अविशेषेण प्रत्यये सामान्ये परे प्रवर्तते। तत्र कितिङ् इति च प्रत्यये परे वृद्धिर्न भवति इति बोधयितुं मृष्टः मृष्टवान् इत्यत्र वृद्धिनिषेधार्थं च युको गुणवृद्धि इति सूत्रे वृद्धिग्रहणम् आवश्यकम्। किञ्च इहार्थं चापि इति वार्तिकम्। मृजेर्वृद्धिरिति सूत्रेण विधीयमाना वृद्धिः अविशेषेण स्थानविशेष अनुच्चारणे अलोन्त्यस्य इति परिभाषया अन्त्यस्य जकारस्य प्राप्नोति। सा च वृद्धिः अन्त्यस्य इकः यथा स्यात् अनिको मा भूदिति बोधयितुं वृद्धिग्रहणम् आवश्यकं भवति। मृज्यर्थमिति चेत् योगविभागात् सिद्धम् इति इदानीं वार्तिकस्य विचारः क्रियते। पुनः पूर्वपक्षी एवं शङ्कते, मृज्यर्थमिति चेत् योगविभागात् सिद्धं मृज्यधातोः अन्त्यस्य अनिकः वृद्धिनिषेधार्थम् इकः सिद्ध्यर्थं च वृद्धिग्रहणम् अनावश्यकं भवति। यतः मृजेर्वृद्धिरचोइणिति इति संहितापाठे मृजेर्वृद्धिरचः इति योगविभागः करिष्यते। ततः इणिति इति अचः इत्यनुवर्तते। मृजुधातोः अचः वृद्धिर्भवति इति प्रथमसूत्रार्थः। अनेन योगविभागेन स्थानिनिर्देशः कृतः इति अन्त्यहलः वृद्धिप्राप्तिर्नास्ति। द्वितीयसूत्रं भवति इणिति इति अचः इत्यनुवर्तते। इति णिति च अचः वृद्धिर्भवति इति सूत्रार्थः। एवञ्च ममार्ज इत्यादि रूपमपि संगतं भवति इत्याशंकायां तटस्थः एवमाशंकते। मृजुधातोः अचः वृद्धिर्भवति इत्युच्यते चेत् ञमाट् मृजुधातोः लङ् एकवचने अडागमस्यापि वृद्धिः प्राप्नोति। मृजुधातोः लङि तिपि शपि लुकि अडागमे मृजेर्वृद्धिरिति सूत्रेण ऋकारस्य वृद्धौ यणादेशे ञमाट् इति रूपं सिद्ध्यति। मृजुधातोः अचः वृद्धिः इत्यर्थस्य स्वीकारे मृजुधातोः अवयवस्य अडागमस्यापि वृद्धिः स्यात् इति चेत् तथा न। वार्तिकाचार्यः लिखति अटि चोक्तम् इति। अनन्त्यविकारे अन्त्यसदेशस्य इति परिभाषया अन्त्यस्य कार्याप्राप्तौ अन्त्यात् पूर्वस्यैव तत्कार्यं कर्तव्यमिति नियमेन मृजुधातोः ऋकारस्य वृद्धिर्भवति न तु ततः पूर्वस्याकारस्येति ञमाट् इति रूपं सिद्ध्यत्येव इति स्थिते सिद्धान्ती एवं कथयति वृद्धिप्रतिषेधानुपत्तिस्त्विक् प्रकरणात् इति। किङिति च इति सूत्रेण विधीयमानो गुणनिषेधः वृद्धिनिषेधश्च एकः एव कर्तव्यः। युको गुणवृद्धि इति सूत्रे वृद्धिग्रहणाभावे किङिति च इत्यत्रापि तस्य अनुवृत्तेः अभावात् सोऽयं निषेधः इग्लक्षणः न भवति। एवं मृजुधातोर्विहिता वृद्धिरपि इग्लक्षणो न भवति। तस्मात् गुरुभूतं योगविभागम् अकृत्वा स्थानिसमर्पणाय अस्या एव उपस्थितिः अंगीकार्येति। एवं स्थिते केचन वैयाकरणाः मृजेः अजादौ संक्रमे विभाषा वृद्धिम् आरभन्ते। यथा परिमृजन्ति परिमार्जन्ति
परिमृजन्तु परिमार्जन्तु परिममृजतु परिममार्जतु इत्यादि। गुणवृद्धि प्रतिषेध विषये किङितः प्रत्ययस्य प्राचां संज्ञा संक्रमः इति। एतानि रूपाणि अत्रापि साधयितुं योगविभागः करिष्यते। मृजेर्वृद्धिरचो भवति ततः अचि किङिति अजादौ च किङिति मृजेर्वृद्धिर्भवति। परिमार्जन्ति परिमार्जन्तु परिममार्जतु इत्यादि। पूर्वं योगविभागेनैव सिद्धे द्वितीय योगविभागः नियमार्थः। अजादावेव किति नान्यत्र इति। मृष्टः मृष्टवान् इत्यादौ। ततः वा इति। अचि किङिति मृजेर्वृद्धिर्वा भवति यथा परिमृजन्ति परिमार्जन्ति परिममार्जतुः इति। एवञ्च एतेषां मते युको गुणवृद्धि इति सूत्रात् किङिति चेति सूत्रे अनुवृत्त्यर्थं वृद्धिग्रहणस्य आवश्यकता नास्तीति, सोऽयं किङिति चेति निषेधश्च इग्लक्षणः इति कथनमपि अनावश्यकं च इत्यभिप्रयन्ति। इदानीं सिचिवृद्धिः परस्मैपदेशी इति सूत्रेण इडादि सिच् प्रत्यये परे वृद्धिर्विधीयते। सा च वृद्धिः अविशेषेण नाम स्थानविशेष अनाश्रयणेन इकः अनिकश्च प्राप्नोति। तत्र सिचि परे इकः प्राप्त्यर्थम् अनिकः निवृत्त्यर्थं च प्रकृतसूत्रे एव वृद्धिग्रहणम् आवश्यकम्। वृद्धिग्रहणे कृते तु गुणवृद्धिशब्दाभ्यां यत्र गुणवृद्धि विधीयेते तत्र इकः इति षष्ठ्यन्तपदस्य उपस्थितेः सिचिवृद्धिरिति सूत्रेण विहिता वृद्धिरपि इक एव भवति, अनिको निवर्तते इति वृद्धिग्रहणं प्रकृतिसूत्रे आवश्यकमेव भवति इति। पूर्वपक्षी आशंकते सिचिवृद्धिरिति सूत्रेण विहिता वृद्धिः अनिको मा भवतु, एक एव भवतु इत्यभिप्रायेण वृद्धिग्रहणम् इको गुणवृद्धि सूत्रे आवश्यकमिति भवद्भिः कथितं। किन्तु कस्य वा अनिकः वृद्धिः प्राप्नोति, कस्य वा वृद्धिः वार्यते वृद्धिग्रहणेन इति। सिद्धान्ते वदति अकारस्य वृद्धिः प्राप्नोति विग्रहणेन च सा वार्यते। यथा अचिकीर्षीत् अजिहीर्षीत् चिकीर्षा इति सन्नन्तः कर्तुम् इच्छा इत्यर्थे कृञ् धातोः इच्छार्थे सन्प्रत्यये कृते चिकीर्षा इति सन्नन्तः भवति। तस्मात् लुङि अडागमे सिचि इडागमे इतश्च इति इकारलोपे अस्तिसि चोपृक्ते इति ईडागमे अचिकीर्षा इस् इति स्थिते अत्र अकारस्य वृद्धिः सिचिवृद्धिः इत्यनेन प्राप्नोति। वृद्धौ कृतायाम् अचिकीर्षीति रूपं नैव भवति। एवञ्च अत्र अकारस्य वृद्धिवारणार्थम् एक एव वृद्धिसिद्ध्यर्थं वृद्धिग्रहणम् आवश्यकम् इति। तदानीं पूर्वपक्षे एवमाशङ्कते अचिकीर्षा इस् इत्यवस्थायां सिचिवृद्धिरिति वृद्धिः प्राप्नोति, एवम् अतोलोपः इत्यकारलोपोऽपि प्राप्नोति। तत्र ण्यल्लोपौ इयङ् यण् गुणवृद्धिदीर्घेभ्यः पूर्वविप्रतिषेधेन इति वार्तिकेन पूर्वविप्रतिषेधम् आश्रित्य अतोलोपः इत्यकारलोपे अचिकीर्षीति रूपं सिद्ध्यतीति अत्र अकारस्य वृद्धिवारणार्थं विग्रहणम् आवश्यकमेव न भवति खलु इति। सिद्धान्ती पुनः विग्रहणस्य अन्यत् प्रयोजनं निरूपयति। आकारस्य तर्हि प्राप्नोति। यथा अयासीत् अवासीत्। या प्रापणेति धातोः लुङि तिपि अडागमे सिचि इतश्च इति इकारलोपे अस्तिसि चोपृक्ते इति ईडागमे या धातोः अनिट्कत्वात् इडभावे आया स इत्यवस्थायां सिचिवृद्धिरिति सूत्रेण आकारस्य वृद्धिः प्राप्नोति। तद्वृद्धेः वारणार्थं सा च वृद्धिः एक एव भवति इति बोधनार्थं च वृद्धिग्रहणम् आवश्यकं भवति खलु इति। पूर्वपक्षी पुनः एवं समादधाति। अत्र आकारस्य वृद्धौ कृतायाम् अकृतायां च आकार एव तिष्ठति, फलभेदः नास्ति। अतः नेदं वृद्धिग्रहणस्य प्रयोजनम् इति। सिद्धान्ती पुनः अन्यत् उदाहरणं दर्शयति।
संध्यक्षरस्य तर्हि वृद्धिः प्राप्नोति। ये ऐ ओ औ एते वर्णाः संध्यक्षराणि इति कथ्यन्ते। सिचिपरे संध्यक्षराणां वृद्धिवारणार्थं सा च वृद्धिः एक एव सिद्ध्यर्थं वृद्धिग्रहणम् आवश्यकम् इति। पूर्वपक्षे समाधत्ते आदे च उपदेशे सितीत् सूत्रेण उपदेशावस्थायामेव एचः आत्मविधानात् वृद्धियोग्यं संध्यक्षरं धातोः अन्ते कुत्रापि नोपलभ्यते। अतः संध्यक्षरस्य वृद्धिवारणार्थं वृद्धिग्रहणम् अनावश्यकमेव इति। तच्छ्रुत्वा अन्यः पूर्वपक्षी पृच्छति उदवोढाम् उदवोढम् इत्यत्र ढलोपे कृते अन्त्यं संध्यक्षरं विद्यते। तद्यथा उत् इत्युपसर्गपूर्वकात् वः प्रापणेति धातोः लिङ्लकारे द्विवचने तस् प्रत्यये अडागमे सिच् प्रत्यये तस्थस्थमिपां तां तं तामः इति ताम् आदेशे वुद् आवः सु ताम् इति स्थिते ढलोपादीनाम् असिद्धत्वात् पूर्वं हलन्तलक्षणा वृद्धिः ततः झलो झलीति सकारलोपे होढः हस्य ढस्याज्झलि पदान्ते च इति ढत्वे झषस्तथोर्धोधः इति तस्य धत्वे ष्टुनाष्टु इति सूत्रेण धकारस्य ढकारे च कृते उद् आवाढ् ढाम् इति जाते ढोढे लोपः इति ढकारलोपे सहि वहोरोदवर्णस्य इत्याकारस्य ओकारे उदवोढाम् इति रूपं भवति। अत्र उदवोढाम् इत्यत्र लुप्तं सिच् प्रत्ययं निमित्तीकृत्य अन्त्यस्य औकारस्य वृद्धिवारणार्थं विग्रहणम् आवश्यकं भवति खलु इति चेत् तथा न। अत्र वृद्धौ कर्तव्यायाम् असिद्धो ढलोपः तस्य असिद्धत्वात् नैतत् अन्त्यं भवति। तत्र अवाढिति ढकारः ढकारान्तः अथवा अवोढिति ढकारान्तः एव भवति न तु एजन्तः। अत्रायं सन्देहो जायते गोशब्दात् आचारक्विपि गौरिव आचरति इत्यर्थे आचारक्विपि कृते अगवीति संध्यक्षरम् अन्त्यमस्ति तस्य कस्मात् वृद्धिः न भवति इति चेत् उच्यते सिचिवृद्धिरिति सूत्रे रोतयिद्धातुः इत्यतः धातुपदम् अनुवर्तते। वस्तुतः तद्व्यर्थं यतः सिचैव धातोराक्षेपे लब्धे पुनः अनुवर्तमानं धातुग्रहणं व्यर्थं सत् औपदेशिकधातूनां विषये एव वृद्धिः प्रवर्तते न त्वन्येषामिति। एवञ्च कव्यादिभ्यः कविरिव आचरति इत्यादिषु अर्थेषु आचारक्विपि अकवयीत् इत्यादौ वृद्धिर्नेति लभ्यते। माधवस्तु अत्रापि वृद्धिं मनुते। बहुलं छन्दसि इत्यतः बहुलग्रहणानुवृत्त्या संध्यक्षरान्तानाम् अधातौ वृद्धिः नास्ति अन्यत्र भवत्येवेति तदाशयः। तेन इना सह वर्तते इति से इहि नाम अस्यापत्यम् इहि इति विष्णोः अपत्यं सः विष्णोः अपत्यम् इत्यर्थे अकार आशब्दात् इप्रत्यये इति रूपं भवति। मन्मथः इति तस्य अर्थः। इना सह वर्तते इति से नाम मन्मथेन सह यः वर्तते सः वसन्तः इत्यर्थे से इत्यादि शब्दादिभ्यः आचारक्विपि अत्र वृद्धिः न भवति। पुनः पूर्वपक्षिणा आशङ्क्यते अभैत्सीत् अच्छैत्सीत् इत्यत्र भिद् धातोः लुङि तिपि अडागमे सिचि अभिद् सु इति स्थिते अत्र सिचिवृद्धिरिति सूत्रेण प्राप्ता वृद्धिः भिधातोः अन्त्यस्य व्यञ्जनस्य प्राप्नोति। युको गुणवृद्धि इति सूत्रे वृद्धिग्रहणे कृते तु सा च वृद्धिः एक एव भवति इति व्यञ्जनस्य वृद्धिवारणं भवति। अतः व्यञ्जनस्य वृद्धिवारणार्थं विग्रहणं सूत्रे आवश्यकम् इति चेत् तथा न। अभैत्सीत् अच्छैत्सीत् इत्यत्र सिचिवृद्धिरिति प्राप्तां वृद्धिं बाधित्वा वद व्रजहलन्तस्य चः इति सूत्रेण वदेः व्रजेः हलन्तस्य च अचो वृद्धिर्भवति सूत्रार्थः। अनेन सूत्रेण वृद्धिर्भविष्यति।
अतोऽत्र दोषः नास्ति। पुनः पूर्वपक्षिणा आशङ्क्यते यत्र वदव्रजेति सूत्रेण विहिता वृद्धिः निषिध्यते अनेन सूत्रेण विहिता वृद्धिः कुत्र निषिध्यते? नेटीति सूत्रेण इडादौ सिचपरे वदव्रजेति सूत्रेण विहित वृद्धेः निषेधः विधीयते इति। यत्र वदव्रजेति सूत्रेण वृद्धिः न भवति तत्र अकोषीत् अमोषीत् इत्यादौ कुश धातोः लुङ्लकारे तिप्रत्यये अडागमे चलिलुङि चलेः सिचि तस्य इडागमे अकुश इस ईतित्यवस्थायां सिचिवृद्धिरिति सूत्रेण धातुः अन्त्यस्य शकारस्य ऊर्ध्वौ प्राप्तायां तद्वारणार्थं सूत्रे विग्रहणम् आवश्यकं भवति खलु इति चेत् अत्रापि सिचिवृद्धिरिति सूत्रविहित वृद्धिरपि नेटीति सूत्रेण निषिध्यते इति। तेन सूत्रेण निषेधः प्रवर्तते इति अत्र वृद्धेः अवकाशः नास्ति। इदानीम् आशंका जायते नेटीति निषेधः वदव्रजेति सूत्रेण विहितस्यैव भवति, यतः पाणिनीयसूत्रक्रमः एवमस्ति सिच् वृद्धिः परस्मैपदेषु अतोरान्तस्य वदव्रजहलन्तस्याचः नेटी इति। अत्र नेटीति निषेधः अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति न्यायमनुसृत्य अनन्तरस्य वदव्रजेत्यस्यैव भवति, न तु व्यवहितस्य सिचिवृद्धिरित्यस्य इति चेत् तथा न। नेटीति निषेधः सिचिवृद्धिरित्यस्यापि प्रवर्तते। कथमिति चेत् लक्षणं हि नाम ध्वनति भ्रमति मुहूर्तमपि नावतिष्ठते। लक्षणं नाम शास्त्रम्। एतत् अविशेषेण विशेषणं विना सामान्यमात्रेण बोधनं तस्य स्वभावः। तथा अत्रैवास्य प्रवृत्तिः इत्यनुक्त्वा सर्वत्र व्याप्रियते। नेटीति सूत्रं वृद्धिमात्रस्य निषेधं कथयति, ध्वनतीत्युच्यते। यो हि अव्यक्तं कथयति सध्वनतीत्युच्यते। एवं यहैव अस्य प्रवृत्तिः इत्यविशेषेण सर्वत्र प्राप्नोति इति भ्रमतीत्युच्यते। एवं मुहूर्तमपि नावतिष्ठते। प्रकृते नेटीति सूत्रमपि बाध्य सामान्यचिन्तापक्षम् आश्रित्य सामान्यरूपेण वदव्रजहलन्तस्याचः यं सिचिवृद्धिः परस्मैपदेषु इत्युभयोः विषये समरूपेणैव प्रवर्तते इति नेटीति निषेधः सिचिवृद्धिरित्यस्यापि स्यात्। अतः प्रकृते अकोषीत् अमोषीदित्यत्र नेटीति सूत्रेण यथा वदव्रजेति बाध्यते एवमेव सिचिवृद्धिरित्यपि सूत्रं बाध्यते। अथवा बाध्य विशेषचिन्तापक्षेपि अकोषीदित्यत्र प्रथमतः सिचिवृद्धिरिति सिचिवृद्धिः प्राप्नोति, तस्याः हलन्तलक्षणावृद्धिः बाधिका भवति। तस्याः सिचिवृद्धिः इत्यस्याश्च नेटीति प्रतिषेधः प्रवर्तते। इदानीम् अस्माकं सन्देहो जायते, अस्ति पुनः क्वचिद् अन्यत्रापि अपवादे प्रतिषिद्धे उत्सर्गोऽपि न भवति इति चेत् उच्यते। सुजाते अश्वसूनृते अध्वर्यो अद्रिभिः सुतं शुक्रं ते अन्यत् इत्यादौ अत्र पूर्वरूपं प्राप्नोति, तथा अवादयोऽपि प्राप्नुवन्ति। तत्र पूर्वरूपे प्रतिषिद्धे अवादयोऽपि न भवन्ति। पुनः सिद्धान्ति एकददेशी यावं वदति वृद्धिग्रहणमुत्तरार्थम् इति। उत्तरसूत्रञ्च किङिति चेत् सूत्रम्। अस्मिन् सूत्रे विद्यमानं वृद्धिपदं किङिति चेत् यत्र अनुवर्तते इति स च निषेधः इग्लक्षणो भवति। सिचिवृद्धिरिति सूत्रेण अविशेषेण वृद्धिर्विधीयते। सा च वृद्धिः किङिति इको मा भूत् इति बोधनार्थं इको गुणवृद्धि सूत्रे वृद्धिग्रहणम् आवश्यकं। यथा न्यनुवीत् न्यधुवीत् अत्र निपूर्वक नुधातोः लुङि तिपि अडागमे नि अनु इस् इति स्थिते गाङ्कुटादिभ्यो णिङित् इति सूत्रेण सिचः ङित्वे सिचिवृद्धिरिति सूत्रेण प्राप्ता वृद्धिः सिचः ङित्वात् किङिति च इत्यनेन निषिध्यते। अयञ्च वृद्धिनिषेधः इको भवति इति अयम् इग्लक्षणः। एवञ्च
वृद्ध्यभावे वुवङि ञनुवीत ञधुवीत इति रूपाणि भवन्ति। एवञ्च किङिति च इत्यत्र अनुवृत्त्यर्थं विग्रहणम् इति चेत् नैतदस्ति प्रयोजनं। यतः अत्र अन्तरङ्गत्वात् ओङादेशे कृते अनन्त्यत्वात् वृद्धिः न प्राप्नोति। ओङादेशः सिचमेव अपेक्षते इत्यन्तरङ्गः, वृद्धिस्तु परस्मैपदपरं सिचमिति बहिरङ्गः। पुनः पूर्वपक्षी पृच्छति, यदि सिचि वृद्धिं बाधित्वा अन्तरङ्गमेव पूर्वं प्रवर्तते तर्हि अकार्षीत् अहार्षीत् इत्यत्र अक्रूसु इत्यवस्थायाम् अन्तरङ्गत्वात् सार्वधातुकेति गुणे रपरत्वे अकर सीत् इति जाते अन्तरङ्गत्वात् सिचि वृद्धिरिति वृद्धिः न प्राप्नोति इति चेत् पूर्वपक्षे एकदेशी एवं समाधत्ते। अकर सीत् इत्यत्र वद वर्जहलन्तस्याचः इति हलन्तत्वात् वृद्धिः क्रियते, आकार्षीत् इति भवत्येव। पूर्वपक्षी पुनः वदति, इह तर्हि न्यस्तारीत् न्यदारीत् इत्यत्र निपूर्वक स्त्रूधातोः लुङि तिपि अडागमे सिचि इडागमे नि अस्त्रु इस् इति स्थिते अंतरंगत्वात् गुणे कृते रपरत्वे च न्यस्तर इस् इति जाते अत्र अनन्त्यत्वात् वृद्धिः न प्राप्नोति। हलन्तलक्षणायाः वदव्रजहलन्तस्याचः इत्यस्य च नेटीति प्रतिषेधः वर्तते इति चेत् पूर्वपक्षे एकदेशी समाधत्ते मा भूतत्र आभ्यां वृद्धिः अतो रान्तस्य इति सूत्रेण वृद्धिर्भविष्यति। पुनः सिद्धान्ती एकदेशी वदति, इह तर्हि अयावीत् अलावीत् इत्यत्र तु युधातोः लुङि तिपि अडागमे सिचि इटि अयु इस् इति स्थिते वृद्धिं बाधित्वा अंतरंगत्वात् गुणे अवादेशे अयवु इस् इति जाते अत्र सिचि वृद्धिरिति वृद्धिः अनन्त्यत्वात् न प्राप्नोति। वदव्रज इत्यस्य नेटीति निषेधः प्रवर्तते। रेफलकारान्तः न भवति इति अतोरान्तस्य इट् सूत्रेण वृद्धिः न प्रवर्तते। एवञ्च कथम् अयावीति रूपं सिद्ध्यति इति चेत् पूर्वपक्षे एकदेशी वदति, अत्रापि अतोरान्तस्य इत्यनेन वृद्धिर्भविष्यति। रान्तस्य इत्यत्र वकारः निर्दिश्यते, तस्य च लोपो व्योर्वरीति लोपः। एवं अयावीत् इत्यत्र अतोरान्तस्य इत्य वृद्धिर्भवति इति समाहितवान्। तर्हि सिद्धान्त्यागदेशी पृच्छति, यदि अतोरान्तस्य इट् सूत्रेण वकारोऽपि प्रश्लिष्यते तर्हि मा भवान् अवीत् मा भवान् मवीत् इत्यत्र अवु मवु धात्वोरपि वकारान्तत्वात् अतोरान्तस्य इति वृद्धिर्भविष्यति इति चेत् तथा न। हिम्यन्त क्षणश्वसजागृणिस्वेदितामिति सूत्रे निस्विग्रहणम् अपनीय तत् स्थाने अविमवि प्रतिषेधार्थं पठ्येते इति मा भवान् अवीत् तथा मा भवान् मवीत् इत्यत्र वृद्धिः निषिध्यते। एवं परिवर्तनेन निस्योः प्रतिषेधोऽपि न वक्तव्यो भवति। गुणे कृते यादेशे च अयादेशे च यान्तानां न इत्येव प्रतिषेधो भविष्यति। एवं स्थिते सिद्धान्ती एकदेशी सिच्यन्तरंग प्रवृत्तिं ज्ञापकेन इत्थं वारयति। आचार्य प्रवृत्तिः ज्ञापयति न सिच्यन्तरंगं भवति इति यदयं पाणिन्याचार्यः अतो हलादेर्लघोः इत्यकारग्रहणं करोति। अकारग्रहणस्य एतत् प्रयोजनं यत् आकोशीत् अमोशीत् इत्यत्र कुश् मुश् धात्वोः उपधाभूतस्य वृद्धिवारणं यदि सिच्यन्तरंगं स्यात् अकारग्रहणम् अनर्थकं स्यात्। आकुश् इस् इत्यवस्थायां गुणे कृते अलघुत्वात् वृद्धिः न भवत्येव। पश्यति त्वाचार्यः न सिच्यन्तरंगं भवति इति अतः अकारग्रहणं करोति। पुनः पूर्वपक्षी पृच्छति, नैतदस्ति ज्ञापकम् अस्ति अन्यदेतस्य वचने प्रयोजनं। यत्र गुणः प्रतिषिध्यते न्यकुटीत्
ञपुटीतित्यादौ कुटादिधातु प्रकृतिक तिङन्ते गाङ्कुटादिभ्योऽणिङित् इति ङित्वात् नी अकुट इस् इत्यवस्थायाम् अंतरंगतया प्राप्तस्य गुणस्य निषेधे ऊर्ध्वबाधनार्थम् अतः इत्यावश्यकमेव भवति। अतः नेदं सिच्यन्तरंगं न भवति इति ज्ञापने समर्थं भवति इति। तदानीं सिद्धान्ती एवं समाधत्ते ह्यन्तक्षणे इति सूत्रे निस्व्यो यत् वृद्धिप्रतिषेधं बोधयति तेन नेह अंतरंगमस्ति इति ज्ञाप्यते। तद्यथा अश्वयीतीत्यादिषु श्विधातोः लुङि तिपि अडागमे सिचि अश्वी इस् इत्यवस्थायां वृद्धिं बाधित्वा प्रथमतः अंतरंगे गणे कृते अयादेहे च अश्वय इस् इति जाते इदानीं यान्तत्वादेव धातोः वृद्धिनिषेधे सिद्धे निस्विग्रहणं व्यर्थीभूय अंतरंगं प्रथमतः न प्रवर्तते इति बोधयति। किंच अतोहलादेर्लघो इति सूत्रे लघो इति पदेनैव लघोः ह्रस्वाकारस्य ग्रहणे सिद्धे पुनः अतः इति पदं व्यर्थीभूय न सिच्यन्तरंगं भवति इति ज्ञापयति। एवञ्च ञनुवीत् ञधुवीत् इत्यादौ उवङ्गं बाधित्वा प्राप्तायाः वृद्धिनिषेधाय इग्लक्षणा सिचवृद्धिः आस्थेयेति किङिति च इति उत्तरसूत्रे अनुवृत्तम् इहार्थं चापि युको गुणवृद्धि सूत्रे वृद्धिग्रहणम् आवश्यकमेव भवति इति सिद्धान्तः क्रियते। एवञ्च इहार्थमपि उत्तरार्थमपि युको गुणवृद्धि सूत्रे वृद्धिग्रहणम् आवश्यकं भवति इति भाष्यकारेण सिद्धान्तः कृतः। इदानीम् अन्यः विषयः अत्र प्रस्तूयते। युको गुणवृद्धि इति सूत्रे इग्रहणं क्रियते। इग्रहणम् आर्त्सन्ध्यक्षर व्यंजन निवृत्त्यर्थम् इति प्रथमतः इग्रहणस्य आकारस्य गुणनिवृत्त्यर्थं संध्यक्षरस्य गुणनिवृत्त्यर्थं व्यंजनस्य गुणनिवृत्त्यर्थं विग्रहणम् आवश्यकं भवति इत्युक्त्वा तत्र अन्ते तावत् व्यंजनस्य गुणनिवृत्त्यर्थं सामगं तत्र पारगः इत्यादिषु गम धातोः डप्रत्यये कृते इदानीं मकारस्य स्थाने गुणरूपेण ओकारः प्राप्नोति तस्य वारणार्थं डत्वम् अपेक्षितं भवति। एवञ्च विग्रहणस्य आवश्यकता वर्तते तत्र निरूपितमस्ति। एवं युको गुणवृद्धि इति सूत्रे विग्रहणं क्रियते चेत् द्यौः पन्थाः सः इमम् इत्यादिष्वपि तत्तत् कार्याणि कः प्राप्नुवन्ति। तद्यथा दिव औत् इति सूत्रेण औकारः विधीयते स च इक एव प्राप्नोति। एवं पन्थाः इत्यत्र पथिमुत्रुभुक्षामात् इति सूत्रेण विहितः आकारः इकारस्य प्राप्नोति। सः इत्यत्र त्यदादीनामः इति सूत्रेण विहितो आकारः तद्शब्दे इकः अभावात् कस्यापि न प्राप्नोति इति एते दोषाः सम्भवन्ति इति चेत् वार्तिकाचार्यः समाधानं वदति संज्ञया विधाने नियमः। संज्ञया विधाने नियमः इति अस्यार्थः अस्मिन् सूत्रे वृद्धिरादय इति सूत्रात् वृद्धिरिति अदेङ्गुणः इति सूत्रात् गुणः इत्यनुवर्तते। तेन गुणशब्देन यत्र गुणः विधीयते एवं वृद्धिशब्देन यत्र वृद्धिर्विधीयते तत्र इकः इति षष्ठ्यन्तं पदमुपतिष्ठते इति सूत्रार्थः। अथवा गुणवृद्ध्यनुवृत्त्यैव सिद्धे सूत्रे पुनः गुणवृद्धिग्रहणं यत्र गुणशब्दम् उच्चार्य एवं वृद्धिशब्दम् उच्चार्य गुणवृद्धि विधीयेते तत्रैव इकः इत्युपस्थितं भवति इत्यर्थं बोधयति इति द्यौरित्यादौ दोषः वार्यते। पुनः आशङ्क्यते वृद्धिरादय इति सूत्रात् अनुवर्तमानं वृद्धिपदम् अदेङ्गुणः इति सूत्रेऽपि सम्बध्नाति इति अदेङ्गां वृद्धिसंज्ञा गुणसंज्ञापि प्राप्नोति इति चेत् तथा न। आदैग्रहणसम्बद्धं वृद्धिग्रहणम् अदेङ्गुणः इत्यत्र अनुवर्तते किन्तु अदेङ्भिः न सम्बध्यते। अत्र आदैज् इत्यनुवृत्तिः न स्वकार्याय किन्तु वृद्धिशब्दस्य अन्यसम्बन्धनिवृत्तये। ततः इको गुणवृद्धि इति इह तु अनुवृत्तम् आदैचो जहाति। कान्तारोत्तरणाय सार्थस्येव त्यागोपादाने। अथवा मण्डूकगतयः अधिकाराः यथा मण्डूकाः उत्प्लुत्य गच्छन्ति तद्वत् अधिकाराः।
वृद्धिशब्दस्य इह आकांक्षावशात् उपस्थापनं न तु अदेङ् इत्यत्र। अथवा एकयोगः करिष्यते वृद्धिरादैजदेङ्गुणः इति, ततः इको गुणवृद्धि इति एकः भवति अध्याह्रियते। वृद्धिरादै च अदेङ्गुणो भवति इत्येकवाक्यत्वं सम्पद्यते। यद्यपि प्रतिपत्तिकाले भवति क्रिया भिद्यते, तथापि एककाला प्रतिपत्तिः इति आदै च सम्बद्धा वृद्धिसंज्ञा आदेङ् सम्बद्धा गुणसंज्ञेति नास्ति वृद्धिसंज्ञायाः आदेङ्भिः सम्बन्धः। अथवा अन्यवचनात् चकाराकरणाच्च प्रकृतापवादो विज्ञायते, यथा उत्सर्गेण प्रसक्तस्यापवादो बाधको भवति इति वार्तिकाचार्यः वार्तिकं निरूपयति। अस्यार्थः आदेङ्गुणः इत्यत्र वृद्धिग्रहणम् अनुवृत्तं सत् सन्दिश्यते, किम् उत्तरार्थैव इहास्य अनुवृत्तिः अथ इहार्थापि इति। सावकाशा च वृद्धिसंज्ञा आदेङ्मात्रोद्देशेन अप्रवृत्तत्वात्, गुणसंज्ञा तु असन्देहात् निरवकाशत्वाच्च वृद्धिसंज्ञा सम्बन्धम् अदेङ्गां बाधते, यथा उत्सर्गेण प्रसक्तस्यापवादो बाधको भवति तद्वत्। अथवा वक्ष्यत्येतत् अनुवर्तन्ते नाम च विधयः न च अनुवर्तनादेव भवन्ति, किं तर्हि यत्नाद् भवन्ति इति। अस्यार्थः वृद्धिग्रहणम् आदेङ्गुणः इत्यत्र अनुवर्तमानमपि यत्नाभावात् आदेङ्भिः न सम्बध्यते। इह नाम इको गुणवृद्धि इति सूत्रे तावत् पुनः गुणवृद्धिग्रहणं यत्नो भवति। अथवा उभयम् आदै च अदेङ् पदयोः उभयोरपि अननुवृत्तिरेव। तद्गुणवृद्धिग्रहणमात्रम् अपेक्षिष्यामहे इति केवलं वृद्धिग्रहणमेवात्र सूत्रे भवतीति, वृद्धिशब्देन यत्र वृद्धिर्विधीयते गुणशब्देन यत्र गुणो विधीयते तत्रैव इकः इति षष्ठ्यन्तपदस्य उपस्थितिर्भवतीति सूत्रार्थः सिद्धः। अयम् अंशः अत्र द्वितीयः अंशः भवति। अनन्तरं तृतीयः अंशः एकः वर्तते। एतत् सूत्रम् अयतत् स्वतन्त्रविधिः भवति वा न वा इति। किन्तु अत्र भाष्यकारेण अन्ते तावत् स्वतन्त्रविधित्वनिराकरणमेव कृतं वर्तते, किन्तु विचारः एवं प्रवृत्तः। इको गुणवृद्धि इति स्वतन्त्रमिदं गुणवृद्ध्योर्विधायकम् इति मनसि कृत्वा पूर्वपक्षिणा आशंका क्रियते षष्ठ्या स्थाने योगत्वादिङ् निवृत्तिः इति। षष्ठ्याः स्थानपदार्थनिरूपितसम्बन्धः अर्थः। इको एणचि इत्यादि सूत्रेषु इकः इति अनर्धार्थसम्बन्धविशेषा षष्ठीति इकः स्थाने इत्यर्थः। एवं यत्र यत्र इकः श्रूयन्ते तत्र सर्वत्रापि गुणेन वा वृद्ध्या वा भाव्यमिति दधि मधु इत्यादिष्वपि इको निवृत्तिः गुणः गुणवृद्ध्यादेशः अवश्यं कर्तव्यः इत्याक्षेपः। इदानीम् इयं शङ्का जायते, सर्वत्रापि इङ्निवृत्तिपूर्वक गुणवृद्ध्यादेशो भवति चेत् मिदेर्गुणः मृजेर्वृद्धिः इत्यनेन पुनः गुणवृद्धिविधानं व्यर्थमेव स्यात् इति चेत् तथा नास्ति। अत्र वार्तिकाचार्यः एवं निरूपयति अन्यतरार्थं पुनर्वचनम् इति। सर्वत्रापि इको गुणवृद्धि सूत्रेण पर्यायेण गुणवृद्ध्योः प्राप्तौ अन्यतरस्य निवृत्त्यर्थं पुनर्वचनं चरितार्थं भवति। यथा सार्वधातुकार्धधातुकयोः इत्यनेन सूत्रेण गुणः विधीयते, सार्वधातुकार्धधातुकयोः परयोः गुण एव प्रवर्तेत न वृद्धिः। यं मृजेर्वृद्धि सूत्रेण मृजधातोः इकः वृद्धिर्विधीयते इति, तत्र मृजेर्वृद्धिः इति इकः एव वृद्धिः भवति न गुणः इति सार्वधातुकार्धधातुकयोः मृजेर्वृद्धिः इत्यादि सूत्राणाम् अर्थः। एवञ्च दधि मधु इत्यत्र इको निवृत्तिः गुणवृद्ध्यादेशः स्यादिति दोषः एव। एवं संप्रसारणे च इत्यन्यद्दूषणवार्तिकम्। संप्रसारणविधायकशास्त्रे इग्गिणः संप्रसारणम् इत्यत्रापि यण इति षष्ठ्याः अनिर्धारितसम्बन्धविशेषत्वात् सर्वत्रापि श्रूयमाणयणां निवृत्तिः इकः कल्पनं भवति इति, याता वाता इत्यत्रापि यणो निवृत्तिः इकः कल्पनं तस्य संप्रसारणसंज्ञा च कर्तव्येति दोषः प्राप्नोति। तर्हि सर्वत्रापि
यणो निवृत्तिः इकः प्रवृत्तिरेव भवति चेत् शङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इति सूत्रेण शङन्तस्य सम्प्रसारणविधानं व्यर्थं भवति खलु इति चेत् तथा नास्ति। विषयार्थं पुनर्वचनम् इति निमित्तनियमनार्थं सूत्रम् आवश्यकं। यथा वचि स्वपि यजादीनां कितीति सूत्रेण सम्प्रसारणं विधीयते। तत्र नियमः क्रियते किति प्रत्यये परे सम्प्रसारणमेव भवति नान्यत् इति। एवं उरण्डपरे च इति तृतीयं दूषणवार्तिकम्। उरण्डपरः इति सूत्रेण ऋकारस्य स्थाने यः अण् सः रपरः सन्नेव प्रवर्तते इति सूत्रार्थः। उः इति स्थानषष्ठी अनिर्धारितसम्बन्धविशेषा च। तथा च यत्र यत्र ऋकारः श्रूयते तत्र सर्वत्रापि ऋकाराणां निवृत्तिः ऋकारस्य स्थाने आन्तरतम आदेशस्य अभावात् सर्वेप्यणः पर्यायेण प्रवर्तन्ते च। एवञ्च कर्तृ हर्तृ इत्यत्रापि ऋकारस्य निवृत्तिः अणः प्रवृत्तिः रपरा भवितव्येति दोषः इति शङ्कायां सिद्धान्तिना उच्यते। सिद्धं तु षष्ठ्यधिकारे वचनात् इति। एतत् वार्तिकं सर्वाक्षेप परिहारकं वार्तिकं। सिद्धं तु सर्वेषाम् आक्षेपाणां परिहारः सिद्धः। कथमिति चेत् षष्ठ्यधिकारे वचनात् षष्ठीस्थाने योग इति सूत्रस्थित षष्ठ्यधिकारे एतेषां सूत्राणां पाठसामर्थ्यात् उरण्डपरः इति सूत्रं षष्ठ्यधिकारे पठितमेव। युकोगुणवृद्धि इग्गिणः इति सूत्रे उरण्डपरः इत्यस्य पूर्वं वा परं वा पठनीये। तथा च अयमर्थः सिद्ध्यति यत्र स्थानषष्ठीनिर्दिष्टस्य उः अण् विधीयते तत्र रपरः इत्युपतिष्ठते इति उरण् सूत्रार्थः। एवं यत्र स्थानषष्ठीनिर्दिष्टस्य गुणवृद्धि विधीयते तत्र इक इति षष्ठ्यन्तं पदम् उपतिष्ठते इति इको गुणवृद्धि सूत्रस्य अर्थः। यत्र च स्थानषष्ठीनिर्दिष्टस्य सम्प्रसारणं विधीयते तत्र इग्गणः इत्युपतिष्ठते इति इग्गणः सम्प्रसारणम् इति सूत्रार्थः। एवञ्च यत्र षष्ठी अङ्गस्य वचिस्योपेजादीनां किति रोतयिद्धातोः इत्यादिष्वेव एतेषाम् उपस्थितिर्भवतीति नैतेषां स्वतन्त्रविधित्वम्। अथवा शास्त्रीयाधिकारः अनभिप्रेतोऽत्र अपेक्षारूपलौकिक अधिकारः अभिप्रेतः। षष्ठीस्थाने योगा इत्यत्र योगविभागः करिष्यते। षष्ठी यदेतत् अनुक्रान्तं तत् यत्र षष्ठी तत्र उपतिष्ठते इत्यर्थः। तत्र योग्यत्वात् अनयोरेवापेक्षा नान्येषां। ततः स्थाने योगा इति षष्ठीत्येतदनुवर्तते। अथवा यः स्वतन्त्रविधिम् अस्य सूत्रस्य बोधयति तेन एतद् वक्तव्यं भवति। सार्वधातुकार्धधातुकयोः सूत्रेण विहितो गुणः याता वाता इत्यत्र कथं न भवति। यदि इको गुणवृद्धि इति सूत्रं तत्र अपेक्षिष्यते इको भावात् गुणो नास्ति इत्युच्यते चेत् तथा सार्वधातुके इत्यस्य इको गुणवृद्धि इत्याकाङ्क्षा एवम् इको गुणवृद्धि इत्यस्यापि सार्वधातुके इति सूत्राकाङ्क्षा भवति। एवञ्च यथा विधेः स्थान्याकाङ्क्षा तथा अस्यापि स्वसम्बन्धिविधेयी बोधक शास्त्रापेक्षेति एकवाक्यतैव। एवञ्च इको गुणवृद्धि सूत्रं स्वतन्त्रविधिः न भवति इति अत्र निर्णयः भाष्यकारेण कृतः।